తమాహ వాద్యం సానో అస్సజ్ఞా వృక్షేణ వాసదింపజాః విక్రామ విక్షదవిపథ్యం విపశ్యంతో నిషక్తినాః యస్యానాసస్థదక్షిణాః యావదా వృక్షా అమృతో జమజస్తే నమో మే అథా నస్తదా భవ తపామాపేదే సత్తమ కృష్ణం గత్తమస్థివ ప్రసారణే వాజాతయ ప్రసాదేగా యువాగారోరీశ్వరే దక్షిణః రాత్రిష్టమన్నాదక్షసే జగదంబార్పణమస్తు అంబే అంబికే అంబాలికే నమానయతి కశ్చన హస్తస్వదస్సుభద్రగాంకాం పీలవాసినీ స్వర్గే లోకే సంప్రోర్వాతాగ్ స్వా ये भूता प्रचरन्ति दिवानक्तं बलिमध्यन्तो विदुरस्य प्रेष्याः तेभ्यो बलिं पुष्टिकामाः राजमजपुष्टिं पुष्टिमतर्दधात् शान्ता पृथिवी शिवमन्तरिक्षं दोर्णो देजवाजन्नो अस्तु शिवादिशत्परिजवच्युतो नाभो विश्वदप्ररीभान्त सर्वतः शान्ति शान्ति शान्तिः वै विष्णुः यज्ञदेवान्ततःप्रतिष्ठति स्तोत्रजहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति गोविन्द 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 जय श्रीराम जय श्रीराम जय अपराधसहस्राणि पूजान्ते कृतान्ते अहर्निशम्भया समस्त परमेश्वर समस्त परमेश्वरी समस्त जनार्दना यदक्षरवरपृष्ठमात्राहीनं तदद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तु ते आपदामुपहरोध भूयो भूयो नमाम्यहम् आपदामपहर्तारो धातारो सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ ऐं ह्रीं श्रीं दुं दुर्गे भगवती मनोग्रहं मदमदा जिह्वा पिशाचीनुत्सादयोत्सादया हितदृष्टि अहितदृष्टि परदृष्टि सर्पदृष्टि सर्वदृष्टि विषन्नाशय नाशय हुं पट् स्वाहा ये भूता प्रचरन्ति दिवानक्तं बलिमध्यन्तो विददस्य प्रेष्याः तेभ्यो बलिं पुष्टिकामाः राजमतिपुष्टो पश्चिमतीर्थ
प्रजहृतियो रामो अश्वतपरिवाद सर्वतश्चान्तिः यज्ञेन यज्ञमयजन्त देवास्तानि सर्वाणि प्रथमान्यासन्न देहानागं महेज्ञ सजन्ते यत्पूर्वे साध्या सन्ति देवाः देवगणाः सर्वे भूतामादाय मत्कृतो इष्टकाम्याय सिद्ध्यर्थं पुनरागमनाय च आवाय देवी देवता गुरुमनमाय दासनाय प्रवेशयामि शुभ्रान्तिं सेवाय प्रगमनाय संपूजकानां परिपालकानां जितेन्द्रजानां च तपोधनानां देशस्य राष्ट्रस्य कुलस्य राज्ञो करोतु शान्तिं भगवान् कुलेशः नन्दन्तु शातकवशवान् शापाः पतन्ति भवयोगिनीनां सा शाम्भवी स्फुरदवापिपरास्तवास्यां यस्याद्गुरोः शरणपङ्कजमेव लभ्यो शिवाद्यमणिपर्यन्तं ब्रह्मादस्तदम्बितो कालाग्न्यादिदिवान्तो जगद्यज्ञेन द्रुप्यतो जगद्यज्ञेन द्रुप्यतो जगद्यज्ञेन द्रुप्यतो न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः न गुरोरधिकं ध्यानं तस्मै श्रीगुरवे नमः मन्त्रमूलं गुरोर्वाक्यो पूजामूलं गुरोः पद